अथ देव्याः कवचम्। ॐ अस्य श्रीचण्डीकवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः चामुण्डा देवता अङ्गन्यासोक्तमातरो बीजं दिग्बन्धदेवतास्तत्त्वं श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमश्चण्डिकायै। मार्कण्डेय उवाच ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्यकश्चिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तत्शृणुस्व महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति ऊष्माण्डेति चतुर्थकं पंचमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गाः प्रकीर्तिताः। उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतो रणे विषमे दुर्गमे चैव भयार्ताः शरणं गताः न तेषां जायते किञ्चित् दशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि। यैस्तु भक्त्या स्मृता नूनं तेषां वृद्धिः प्रजायते ये त्वां स्मरन्ति देवेशि रक्षसे तान्न संशयः। प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मीः पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वाः सर्वयोगसमन्विताः नानाभरणशोभाढ्या नानारत्नोपशोभिताः दृश्यन्ते रथमारूढा दैव्यः क्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च शार्ङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानीत्थं देवानां च हिताय वै। नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवि दुष्प्रेक्षे शत्रूणां भयवर्धिनी। प्राच्यां रक्षतु मामैन्द्री आग्नेयामग्निदेवता दक्षिणेवतु वाराही नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेत् वायव्यां मृगवाहिनी उदीच्यां पातु कौमारी ऐशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् ततस्ताद्वैष्णवी तथा। एवं दशदिशो रक्षेत् चामुण्डा शववाहना जया मे जागृतः पातु विजया पातु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे चापराजिता शिखामुद्योतिनी रक्षे दुमामूर्ध्नि व्यवस्थिता मालाधरे ललाटे च भ्रुवौ रक्षेद् यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यवघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलो कालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षेद् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिः कण्ठे नलिकां नलकूबरी स्कन्दयोः खड्गिनी रक्षेद्
बाहू मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षे दम्बिका चाङ्गुलीषु च नखाञ्चुलेश्वरी रक्षेत् कुक्षौ रक्षेत् कुलेश्वरी स्तनौ रक्षेन्महादेवी मनः शोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामनी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतना कामिका मेढ्रं गुदे महिषवाहिनी कट्यां भगवती रक्षेत् जानुनी विन्ध्यवासिनी जङ्घे महाबला रक्षेत् सर्वकामप्रदायिनी गुल्फयोर्नारसिंही च पादपृष्ठे तु तेजसी पादाङ्गुलीषु श्रीरक्षेत् पादाधस्थलवासिनी नखां दृष्टाकराली च केशांश्चैवोर्ध्वकेशिनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसा मांसान् न्यस्थिमेदांसि पार्वती अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी नखज्वाला मभेद्याः सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेत् छायां क्षत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्षेन्मे धर्मधारिणी प्राणापानौ तथा व्यान मुदानं च समानकं वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजस्तमश्चैव रक्षेन्नारायणी सदा आयु रक्षतु वाराही धर्मं रक्षतु वैष्णवी यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेन्महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्थानं सुपथा रक्षेन् मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता रक्षाहीनं तु यस्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेत्तु यदिच्छेच्छुभमात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानां दुर्लभं यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः जीवेद्वर्षशतं साग्रमपमृत्यु विवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम् अभिचाराणि शर्वाणि मन्त्रयन्त्राणि भूतले भूचराखेचराश्चैव जलजाश्चोपदेशिकाः सहजा कुलजा माला डाकिनी शाकनी तथा अन्तरिक्षश्चरा घोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालाः कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मनोन्नतिर्भवेद्राज्ञस्तेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं धत्ते शशैलवनकाननं तावत् तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रिकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते ॐ इति देव्या कवचं सम्पूर्णम्। अथार्गलास्तोत्रम् ॐ अस्य श्रीर्गलास्तोत्रमन्त्रस्य विष्णुर्ऋषिः अनुष्टुप् छन्दः श्रीमहालक्ष्मीर्देवता
श्रीजगदम्बा प्रीतये सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमश्चण्डिकायै। मार्कण्डेय उवाच ॐ जयन्ती मङ्गलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तुते। जयत्वं देवी चामुण्डे जय भूतार्तिहारिणी जय सर्वगते देवी कालरात्रि नमोऽस्तुते। मधुकैटभ विद्रावि विधातृवरदे नमः। रूपं देहि जयं देहि यशो देहि द्विषो जहि महिषासुरनिर्नाशि भक्तानां सुखदे नमः। रूपं देहि जयं देहि यशो देहि द्विषो जहि रक्तबीजवदे देवी चण्डमुण्डविनाशिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि शुम्भस्यैव निशुम्भस्य धूम्राक्षस्य च मर्दिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि न तेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे। रूपं देहि जयं देहि यशो देहि द्विषो जहि स्तुवद्भ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि चण्डिके सततं ये त्वा मर्जयन्तीह भक्तितः। रूपं देहि जयं देहि यशो देहि द्विषो जहि देहि सौभाग्यमारोग्यं देहि मे परमं सुखं। रूपं देहि जयं देहि यशो देहि द्विषो जहि विदेहि द्विषतां नाशं विदेहि बलमुच्चकैः। रूपं देहि जयं देहि यशो देहि द्विषो जहि विदेहि देवि कल्याणं विदेहि परमां श्रियं। रूपं देहि जयं देहि यशो देहि द्विषो जहि सुरासुरशिरोरत्न निघ्रिष्टचरणेऽम्बिके। रूपं देहि जयं देहि यशो देहि द्विषो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु। रूपं देहि जयं देहि यशो देहि द्विषो जहि प्रचण्डदैत्यदर्पघ्ने चण्डिके प्रणताय मे। रूपं देहि जयं देहि यशो देहि द्विषो जहि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरी। रूपं देहि जयं देहि यशो देहि द्विषो जहि कृष्णेन संस्तुते देवी शश्वद्भक्त्या सदाम्बिके। रूपं देहि जयं देहि यशो देहि द्विषो जहि हिमाचलसुता नाथ संस्तुते परमेश्वरी। रूपं देहि जयं देहि यशो देहि द्विषो जहि इन्द्राणीपति सद्भाव पूजिते परमेश्वरी। रूपं देहि जयं देहि यशो देहि द्विषो जहि देवी प्रचण्डदोर्दण्ड दैत्यदर्पविनाशिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि देवी भक्तजनोद्दाम दत्तानन्दोदयेऽम्बिके। रूपं देहि जयं देहि यशो देहि द्विषो जहि पत्नी मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम्। इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः स तु सप्तशती संख्या वरमाप्नोति सम्पदाम्। ॐ इति देव्यार्गलास्तोत्रं सम्पूर्णम्। अथ कीलकम्। ॐ अस्य श्रीकीलकमन्त्रस्य शिवऋषिः अनुष्टुप्छन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थं सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमश्चण्डिकायै। मार्कण्डेय उवाच ॐ विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्धधारिणे सर्वमेतद्विजानीयान् मन्त्राणामभिकीलकं सोऽपि क्षेमं वाप्नोति सततं जाप्य तत्परः। सिद्ध्यन्तुच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यति।
न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्धेत सर्वमुच्चाटनादिकं समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभं स्तोत्रं वै चण्डिकायास्तु तच्च गुप्तं चकारसः समाप्तिर्न च पुण्यस्य तां यथा वन्नियन्त्रणां सोऽपि क्षेममवाप्नोति सर्वमेवं न संशयः कृष्णायां वा चतुर्दश्यामष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्कीलां विधायैनां नित्यं जपति संस्फुटं स सिद्धः स गणः सोऽपि गन्धर्वो जायते नरः न चैवाप्यटतस्तस्य भयं क्वापीह जायते नापमृत्युवशं याति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत न कुर्वाणो विनश्यति ज्ञात्वा प्रारभ्य कुर्वीत न कुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नमिदं प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभं शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पतिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिः परो मोक्षः स्तूयते सानकिं जनै ॐ इति देव्याः कीलकस्तोत्रं सम्पूर्णम्। ॐ श्री दुर्गायै नमः। अथ प्रथमोऽध्यायः विनियोगः। ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेदस्वरूपं श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रपाठे विनियोगः। ध्यानम्। ॐ खड्गं चक्रगदेषु चापपरिघान् शूलम्बुशुण्डीं शिरः शङ्खं सन्ददतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलस्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौत्सपिते हरौ कमलजो हन्तुं मधुं कैटभम्। ॐ नमश्चण्डिकायै। ॐ ऐं मार्कण्डेय उवाच सावर्णिः सूर्यतनयो यो मनो कथ्यतेष्टमः निशामयतदुत्पत्तिं विस्तरात् गदतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयो रवेः स्वारोजिषेऽन्तरे पूर्वं चैत्रपञ्चशमुद्भवः सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्रान् वौरसान् बभूवु सत्रपो भूपाः ओलाविध्वंसिनस्तथा तस्य तैरभवद्युद्धमतिप्रबलदण्डिनः न्यूनैरपि शतैर्युद्धे ओलाविध्वंसिभिर्जितः ततः स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतं तत्रापि स्वपरे ततो मृगया व्याजेन यदस्वाम्यः स भूपतिः एकाकी हयमारुह्य जगामगहनं वनं स तत्राश्रमभद्राक्षीत् द्विजवर्यस्य मेधशः प्रशान्तस्वापदाकीर्णं मुनिशिष्योपशोभितं तस्थौकं चित्सकालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरन् तस्मिन् मुनिवराश्रमे सोचिन्तयत्तदा तत्र मत्वा कृष्टचेतनः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्वृत्तैस्तैरसद्वृत्तैर्धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरहस्ति सदा मदः मम वैरिवशं यातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं तेद्य पूर्वन्त्यन्यमहीभ्रतां
असम्यग्व्ययशीलैस्ते पूर्वद्भिः सततं व्ययं सञ्चितः सोऽति दुःखेन क्षयं कोशो गमिष्यति। एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यास्ये वैश्यमेकं ददर्शशः सपृष्ठस्तेन कस्त्वं भो हेतुश्चागमनेऽत्र कः शशोकैव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्णवचस्तस्य भूपतेः प्रणयोदितं प्रत्युवाच सतं वैश्यः प्रश्रयावनतो नृपं वैश्य उवाच समादृढनाम वैश्योः मुत्पन्नो धनिनां कुले पुत्रदारे निरतश्च धनलोभादसाधुभिः विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनं वनमभ्यागतो दुःखी निरस्तस्ताप्तबन्धुभिः सोऽहं न विद्मे पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किं नु तेषां गृहे क्षेममक्षेमं किं नु साम्प्रतं कथं ते किं नु सद्वृत्वा दुर्वृत्ताः किं नु मे सुताः। राजोवाच यैर्निरस्तो भवान् लुब्धैः पुत्रदाराधिविर्धनैः तेषु किं भवतः स्नेहः अनुबध्नाति मानसं। वैश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः ये संत्यज्य पितृस्नेहं धनुलब्धैर्निराकृतः पतिस्वजनहार्दं च हार्दिते स्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेम प्रवणं चित्तं वेगुणे स्वविबन्धुषु तेषां कृते मे निःश्वासो दोर्मनस्यं न जायते करोमि किं यन्न मनस्ते स्वप्रीतिषु निष्ठुरम्। मार्कण्डे उवाच ततस्तौ सहितो विप्र तं मुनिं समुपस्थितौ समाधृन्नाम वैश्योऽसौ स च पार्थिवसत्तमः कृत्वा तुथौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टौ कथा काश्चिच्चक्रतुर्वस्य पार्थिवौ। राज उवाच भगवन् त्वामहं पृष्टुमिच्छाम्येकं वदस्व तत् दुःखाय यन्मे मनसः स्वचित्तायत्ततां विना मत्त्वं गतराज्यस्य राज्याङ्गे स्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा अयं चानिकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः स्वजनेन च संयुक्तस्तेषु हार्दी तथाप्यति एवमेष तथाहं च द्वावप्यन्त्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभागा यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता। ऋषर उवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभागा ज्ञाति चैवं पृथक् पृथक् दिवान्धा प्राणिनं केचिद्रात्रावन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजा सत्यं किं तु तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षी मृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यस्तथोभयोः ज्ञानेऽपि सति पश्यैतान् पतङ्गाञ्चान् वचञ्चुषु कणमोक्षादृतान् धृतान् मोहात् पीड्यमानानपि क्षुधा मानुषामनुजव्याघ्र साभिलाषा सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतां किं न पश्यसि तथापि ममता वर्ते मोहगर्ते निपातिताः महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्रः विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरश्चैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगते तच्चराचरम् सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तिर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी। राजोवाच भगवन् का हि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मायाश्च किं द्विजा यत्प्रभावा च सा देवी यत्स्वरूपा तदुद्भवा
तत्सर्वं श्रोतुमिच्छामि तत्तो ब्रह्मा विदाम्बर। ऋषिरुवाच नित्येव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम। देवानां कार्यसिद्ध्यर्था माविर्भवति सा तदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते। योगनिद्रां तथा विष्णुर्जगत्ते कारणविकृते आस्तीर्यमीशमवजत् कल्पान्ते भगवान् प्रभुः। तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्माणमुद्यतौ। स नाभिकमले विष्णोः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनं तुष्टावयोगनिद्रां तामेकाग्रहृदस्थितः। विबोधनार्थाय हरिर्नेत्रकृतालयं विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णो ऋतुलां तेजस प्रभुः। ब्रह्मोवाच त्वं स्वाहा त्वं सुधा त्वं मीव षट्कारः स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः। त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयि तद्ध्यार्यते विश्वं त्वयि तत्सृज्यते जगत् त्वयि तुत्पाल्यते देवी त्वमत्सन्ते च सर्वदा। विसृष्टो सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मने। महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भगवती महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा। त्वं श्रीस्त्वमीश्वरीस्त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्त्वा तुष्टिस्त्वं शान्तिक्षान्तिरेव च। खड्गनी शूलनी घोरा गदनी चक्रणी तथा शङ्खिनी चापनी बाणा भुसण्डी परिघायुधा सौम्यः सौम्यतरा शेषा सौम्येभ्यस्त्यतिसुन्दरी परापराणां परमा त्वमेव परमेश्वरी। यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा। यया त्वया जगत्सृष्टा जगत्पात्यतियो जगत् सोऽपि निद्रावशं नीतः कस्त्वां स्तोतु महेश्वरः। विष्णुः शरीरग्रहण महमीशान एव च कारितास्ते यतो तस्त्वां कः स्तोतुं शक्तिमान् भवेत्। सा त्वमित्त्वं प्रभावैः स्वैरुदारैर्देवि संस्तुता मोहयैतो दुराधर्षा वसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नियतो मुच्यतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ। ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैटभौ। नेत्रास्य नासिका बाहु हृदयेभ्यस्तथोरसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः। एकार्णवे हि शयना ततः स ददृशे ततौ मधुकैटभौ दुरात्माना मतिवीर्यपराक्रमौ क्रोधरक्ते क्षणावत्तुं ब्रह्माणं जनितोद्यमौ। समुत्थाय ततस्ताभ्यां युधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः। तावप्यतिबलोन्मत्तौ महामाया विमोहितौ उक्तवन्तौ वरोस्मत्तो प्रियतामिति केशवम्। श्रीभगवानुवाच भवेतामद्य मे तुष्टौ मम वध्या उहावपि किमन्येन वरेणात्र एतावद्धि मम। ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः आवां जहेन यत्रोर्वि सलिलेन परिप्लुता। ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रं गदाभ्रता कृत्वा चक्रेण वेच्छिन्ने जगने शिरसि तयो। एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते। ओम जय जय श्री मार्कंडे पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये प्रथमोऽध्यायः श्री दुर्गार्पणमस्तु। ओम अथ द्वितीयो
षष्ठोऽध्यायः। ॐ मध्यं चरित्रस्य विष्णु ऋषिः महालक्ष्मीर्देवता पुष्टिच्छन्दः शाकम्भरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदः स्वरूपं श्रीमहालक्ष्मीप्रीत्यर्थं मध्यं चरित्रपाठे विनियोगः। ध्यानम्। ॐ मक्षस्रक्वरशुं गजेषु कुलशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनं शूलं पाशुसुदर्शने च दधतीं हस्तैः प्रसन्नाननां सेवे सैरिव मर्दिनीं महा लक्ष्मीं सरोजस्थिताम्। ॐ ह्रीं ऋषिरुवाच देवाश्रमभूत्युद्धं पूर्णमब्धशतं पुरा महिषेषुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्ये देवसैन्यं पराजितं जित्वा च सकलान् देवा विद्रोभून्महिषासुरः। ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गदास्तत्र यत्रेष गरुडध्वजौ यथावृतं तयोस्तद्गन् महिषासुरचेष्टितं तदशा कथयामासुर्देवाभिभवविस्तरं सूर्येन्द्राग्निर्नेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति। स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना। एतद्वा कथितं सर्व मम रारविचेष्टितं शरणं वः प्रपन्नास्मो वदस्तस्य विचिन्त्यताम्। इत्थं निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च त्रिकुटिकुटिलाननौ ततोऽधिकोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्रां महत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां चक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैद्यं समगच्छत। अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्थं तदभून्नारी व्याप्तलोकत्रयं दुषा यदभूच्छाम्भवं तेजस्तेन जायत तन्मुखं याम्येन चाभवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं च इन्द्रेण च चाभवत् वारुणेन च जङ्घोरु नितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्करततेजसा पशूनां च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तन्ताः सम्भूताः प्राजापत्येन तेजसा नेनत्रियतं यज्ञे तथा पावकतेजसा भ्रुवो च सन्धयोस्तेजः श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा। ततः समस्तदेवानां तेजोराशेषमुद्भवां तां विलोक्य मुदं प्रापु रमरामहिषार्दिता। शूलं शूलाद्विनिष्कृत्य ददौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य सुचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे दधेषुधि वज्रमिन्द्रः समुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षौ घण्टामैरावताद्गजात् कालदण्डाद्यमोदण्डं पाशं चाम्बूपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलं समस्तरोमकूपेषु निजरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याः शर्म च निर्मलं क्षीरोदश्चामलं हार मजरे च दधाम्बरे चूडामणिं तथा दिव्यं कुण्डले घटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वत् द्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं जाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं नृदंसनम् अम्लानपङ्कजां मालां शिरस्यूरविचापराम् अददज्जलधिस्तस्यै पङ्कजं चातिशोभनं हिमवान् वाहनं सिंहं रत्नानि विविधानि च दावशून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेषु महामणिविभूषितं
नागहारं ददौ तस्यै तत्ते च पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिताननादोच्चैः साट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृष्णमापूरितं नभः मायतातिमहता प्रतिशब्दो महानुभूत् चक्षुभुःशकलालोकाः समुद्राशचकम्पिरे चचालवसुधाच्चेलु शकलाश्च महीधराः जयति देवाश्च मुदा तमूचुः सिंहवाहिनीं तुष्टुर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यमरारयः सन्नद्धाखिलसैन्यास्ते समुत्तस्तुरुदायुधाः आकिमेदिदक्रोधा दाभाश्च महिषासुरः विधावत्तं शब्द वससैरसुरैर्वृतः सदर्शतो देवीं व्याप्तलोकत्रयां तुषा पादाक्रान्त्यानतभुवं किरीटोल्लेखिताम्बरं शोभिताशेषपातालां धनुर्जानिस्तुनेन ताम् दिशो भुजसहस्रेण समन्ताद्व्याप्तसंस्थितां ततः प्रवृत्ते युद्धं तया देव्या सुरद्विषां शस्त्रास्ते बहुधा मुक्तै राधेऽपि महिषासुरसेनानीश्चिक्षुराख्यो महासुरः यूधे चामरश्चान्ये चतुरङ्गबलान्वितः तथा नामयुतैः षड्भिः पृथग्राख्यो महासुरः अयुध्यतायुतानां च सहस्रेण महानुः पञ्चाशद्भिश्च नियुतैः असिलोमा महासुरः अयुतानां सुतैः षड्भिर्भास्कलो युधे रणे अजवासी सहस्रौघैः रैनेकैः परिवारितः ऋतोरथानां कोट्या च युद्धे तस्मिन् युध्यत विडालाख्ययुतानां च पञ्चाशद्भिरथायुतैः युधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुधशो रथनागहयै वृताः युधो संयुगे देव्या स तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृद्धो युद्धे तत्राभून्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा योधोः संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्चाचक्षुः शक्ति केचिद्भाषां तथा परे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमु सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद द्विशस्त्रास्त्रवर्षणी अनायस्तानना देवी स्तूयमाना सुदर्शिभिः मोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धो धृतसचो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्वहुतासनः विश्वासान्मुचेयांश्च युध्यमाना रणेऽम्बिका तैव सद्यः सम्भूता गणाशतसहस्रशः युधुस्ते परशुभिर्विन्दिपालाशुपिट्टिसैः नाशयन्तो सुरगणां देवी शक्त्योपबृंहिताः अबाधयन्त पटहान् गणाशङ्कास्तथा परे मृदगांश्च तथैवान्ये तस्मिन् युद्धे महोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च दशो निजगानमहासुरान् पादयामास चैवान्यान् घण्टास्वनविमोहितान् असुरान् द्विपाशेन बद्ध्वा चान्यान् दर्शयत् केचिद्विधातास्तीक्ष्णैः खड्गपातैस्तथा परे बोधितानिपातेन गदया भुविशेरते वेमुश्च केचिद्रुधिरं मुसलेन भृशं हताः केचिन्निपतिता भूमौ भिन्नाशूलेन वक्षसि निरन्तरा शरोघेन कृता केचिद्रणाशिरे सेनानुकारिणः प्राणान् मुचुस्त्रिदशार्दनाः येषांसिद्भावश्चिन्ना छिन्नद्वीवा परे शिरांसि ते दुरन्येषा मन्ये मध्ये वितारिता विच्छिन्नजङ्घास्तपरे पेतुर्भ्यां महासुराः एकबाह्वक्षचरणाः केचिद्देव्या कृताः छिन्नेऽपि चान्ये शिरसि पतिता पुनरुत्थिताः कबन्धायुधुर्देव्या गृहीतपरमायुधाः मृदुश्चापरे तत्रायुधे तु जलयाश्रिताः कबन्धाश्चिन्नशिरसः खड्गसप्तष्टिपाणयः तिष्ठतिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरदनागाश्वैरसुरैश्च वसुन्धरा
आगम्य साभवत्तत्र यत्राभूत्समहारणः शोणितोघा महानद्यः सद्यस्तत्र प्रशुश्रुवुः मध्ये चारुसुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यमसुराणां दताम्बिका निन्ये क्षयं दधा वह्नि तृणदारो महाचयं सतसिंहो महानाद मुत्सृजन्दुतकेशरः शरीरेभ्यो मरारेण मसूनिव विचिन्त्यति देव्या गणैश्च तैस्तत्र कृतं युद्धं महासुरैः तथेषां तुतुषुर्देव्या पुष्पवृष्टिमुचो दिवि। ओं जय जय श्रीमार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये श्रीदुर्गार्पणमस्तु। इति द्वितीयोऽध्यायः। ओम अथ तृतीयोऽध्यायः। ध्यानम् उद्याद्भानुसहस्रकान्तिमृणक्षौमां शिरोमालिकां रक्तालिप्तपयोधरां जपपटीं विद्यामभीतिं वरं हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्तारविन्दश्रियं देवीं बद्धैमांशुरत्नमुकुटां वन्दे रविन्दस्थिताम्। ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानीश्चक्षुरकोपात् जयोद्युमताम्बिकां स देवीं शरवर्षेण वुवर्षसमरे सुरः यथा मेरुगिरे शृङ्गं तोयवर्षेण तोयदः दस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैर्यन्तारं चैव वाजिनां चिच्छेद च धनुस्वसद्यो ध्वजं चाति समुच्छ्रितं विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः अभ्यधावत तां देवीं खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघानभुजे सव्ये देवीमप्यतिवेगवान् तस्या खड्गो भुजं प्राप्य पफालनृपनन्दन ततो जग्राहशूलं स कोपादरुणलोचनः विक्षेप च ततस्तस्तु भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिरविबिम्बविवाम्बरात् दृष्ट्वा ददाव तत्शूलं देवी शूलममुञ्चत तत्शूलं स दधातेन नीतं स च महासुरः अदेतस्मिन् महावीर्ये महिषस्य च मूपतौ आजगामगजारूढश्चामरस्त्रिदशार्दनः सोऽपि शक्तिं मुमोचाथ देव्यास्तामम्बिका द्रुतं हुङ्काराभियतां भूमौ पातयामास निष्प्रभां भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरः शूलं बाणैस्ततिभिषाञ्छिनत् ततः सिंहसमुत्पत्य गजकुम्भान्तरे स्थितः वायुयुद्धेन युधे तेनोच्चैस्त्रिदशारिणा युध्यमानौ ततस्तौ तु तस्मान्नागान्महीं गतौ युधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात्कमुत्पत्य निपत्य च मृगारिणा परप्रहारेण शिरश्च मरस्य पृथक् कृतम् उदग्रश्चरणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव करालश्च निपातितः देवी क्रुद्धा गदापातैश्चूर्णयामास चोद्धतं वाष्कलं भिन्दिपालेन बाणैस्ताम्रं तदान्धकम् उग्रास्य मुग्रवीर्यं च तथैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जगान परमेश्वरी बिडालस्यासिनाकायात् पातयामास वै शिरः दुर्धुरं दुर्मुखं चोभौर्क्षरेर्निन्येयमक्षयम् एवं संक्षीयमाणे तु स्वसैन्यमहामहिषासुरः माहिषेन स्वरूपेण त्रासयामास तान् गणान् कांश्चित्तुण्डप्रहारेण पुरक्षेपैस्तथा परान् लाङ्गूलताडिताश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन कांश्चिद्दपरान् नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपातप्रथमानीकमभ्यधावत सोऽसुरः सिंहं हन्तुं महादेव्याः
कोपं चक्रे ततोऽम्बिका सोऽपि गोपान् महावीर्यः पुरक्षुण्णमहीतलः सिंहाभ्यां पर्वतान्नुश्चां चिक्षेपजननाद च निर्वेगभ्रमणविक्षुण्णा महीतस्य व्यशीर्यत लाङ्गूलेन हतश्चाब्धि प्लावयामास सर्वतः धृतशृङ्गविभिन्नाश्च खण्डं खण्डं यूर्घना श्वासानिलास्ता शतशो निपेतुर्नवशोचलाः इति क्रोधसमाधमात मापतन्तं भासुरं दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदाकरोत् सा क्षिप्त्वा तस्य वैपाशं तं बबन्धमहासुरं तत्याज्यमाहिषं रूपं सोऽपि बद्धो महामृधे ततः सिंहोऽभवत् सद्यो यावत् तस्याम्बिका शिरः छिनत्ति तावत् पुरुषः खड्गपाणिरदृश्यत हृत एवाशु पुरुषं देवी चिक्षेदशायकैः तं खड्गचर्पणा सार्ध तदा सोऽभून्महागजः करेण च महासिंहं तं तच्चकर्ष जगर्ष च कर्षतस्तु करं देवी खड्गेन निरगृन्तत ततो महासुरो भूयो माहिषं वपुरा स्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं ततः क्रुद्धा जगन्माता चण्डिकापानमुत्तमम् उपौ पुनः पुनश्चैव जहासारुणलोचना ननर्दचासुरः सोऽपि बलवीर्यमदोद्धता विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिभूधरान् सा च तान् प्रहितांस्तेन चूर्णयन्ति शरोत्करैः उवाच तं मदोद्धूत मुखरागाकुलाक्षरं देव्य उवाच गर्ज गर्ज क्षणं मूढ मधु यावत् पिबाम्यहं मया त्वयि हतेऽत्रैव गर्जयिष्यान्तु देवताः ऋषिरुवाच एवमुक्ता समुत्पत्य सारूढा तं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् तथा सोऽपि पदाक्रान्तस्तया निजमुखात् ततः अर्धनिष्क्रान्ते वासीत् देव्या वीर्यसंवृता अर्धनिष्क्रान्ते वासौ युध्यमानो महासुरः तया महाशिना देव्या शिरच्छिद्वा निपातितः ततो हाहाकृतं सर्वं दैत्यसैन्यं निनाशतत् प्रहर्षं च परं जग्मुः सकला देवतागणाः तुष्टुस्तां सुरादेवीं सह दिव्यैर्महर्षिभिः जगुरुगन्धर्वपतयो ननृतुप्स्याप्सरोगणाः। ॐ जय जय श्री मार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये श्रीदुर्गार्पणमस्तु। तृतीयोऽध्यायः। ॐ अथ चतुर्थोऽध्यायः। ध्यानम् कालाभ्राभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेद्दुर्गां जयाख्यां त्रिदृशपरिवृतां सेवितां सिद्धिकामैः। ऋषिरुवाच शक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टुवुः प्रणतिनं ऋषिरोधरांसा वाग्भिः प्रहर्षपुलकोद्गमचारुदेहाः। देव्या यया ततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्यां भक्त्या नता स्म विदता दुशुभानिशानः। यस्याः प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तुमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभभयस्य मतिं करोतु। या श्री स्वयं सुकृतिनां भवने स्वलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजन प्रभवस्य लज्जा तां त्वां नताः स्म परिपालय देवि विश्वम्। किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चातिवीर्यमसुरक्षयकारि भूरि किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणाधिकेषु
हेतुः समस्तजगतां त्रिगुणापि दोषैर्न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूतमव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्या समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहासि वै पितृगणस्य च तृप्तिहेतु रुच्चार्यसे त्वमत एव जनैः स्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रतात्वमभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैर्विद्याशिषा भगवती परमा हि देवी शब्दात्मिका सुविमलर्घ्यजुषां निधानमुद्गीरथम्य पदपाठवतां दशाम्नां देवित्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्ति अन्ते मेधासि देवि विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौरसङ्गा श्रीकैटभारहृदये अकृताधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईषत्सहासममलं परिपूर्णचन्द्र बिम्बानुकारिकनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहृद्रमात्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवि कुपुतिं भ्रुकुटीकराल मद्युच्चशाङ्गसदृशच्छवियन्न सद्यः प्राणान्मुमोच महिषस्तदतीव चित्रं कैर्जीव्यते हि कुपितान्तकदर्शनेन देवि प्रसीद परमा भवती भवाय सद्यो विनाशयति कोपवती कुलानि विज्ञातमेतदधुनैव यदस्तमेत नीतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां स यशांसि न च सीदति धर्मवर्गः धन्यास्त एव निवृतात्मज भृत्यधारा येषां सदाभ्युदयदा भवति प्रसन्ना धर्माणि देवि सकलानि सदैव कर्म नित्याधृतः प्रतिदिनं सुकृती करोति स्वर्गं प्रयाति च ततो भवति प्रसादात् लोकत्रये विफलदान्नु देवि तेन दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणि कात्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता एभिर्हतैर्जगदुपैति सुखं तथैति कुर्वन्तु नाम नरकाय चिराय पापम् संग्राम मृत्युमधिगमदिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवी दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरानरिषु यत्प्रहिणोषि शस्त्रं लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता इत्थं मतिर्भवति ते स्वपितेति साध्वी खड्गप्रभानिकरविस्फुरणैस्ततोग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणां यन्नागता विलयमंशुमदिन्दुखण्ड योग्याननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देवि शीलम् रूपं तथैतद् विचिन्त्यमतुल्यमन्यैः वीर्यं च हन्त्र हृतदेव पराक्रमाणां वैरिस्वपि प्रकटितैव दया त्वयेत्थं केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यति हारिकुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्यैव देवि वरदे भुवनद्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीतादिवं रिपुगणा भयमप्यपास्त मस्माकमुन्मतु सुरारिभवं नमस्ते शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टास्वनेन न पाहि चापज्यानि स्वनेन च राज्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरि सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षास्मास्तथा भुवम् खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः ऋषिरुवाच एवं स्तुतासुरैर्दिव्यै कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसादसमुखे समस्तान् प्रणतान् सुरान् देव्यौवाच व्रियतां त्रिदशाः सर्वे यदस्मत्तोऽभिवाञ्छितं देवाऊचुः भगवत्या कृतं सर्वा न किञ्चिदवशिष्यते
यदहं नियतः शत्रुरस्माकं महिषासुरः यदि चापि वरो देयस्तयास्माकं महेश्वरी संस्मृता संस्मृतात्पन्नो हिंसेथा परमापदः यश्चामर्त्यस्तवेरेभिस्त्वां तोष्यद्य मलानने तस्य वित्तर्धिविभवैर्धनदारादिसम्पदां वृद्धये स्वत्प्रसन्ना त्वं भवेदा सर्वदाम्बिके। ऋषिरुवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप इत्येतत्कथितं भूपा सम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयैतेषणी पुनश्च गौरीदेहात् सा समुद्भूता यथावभवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुस्व मया ख्यातं यथावत् कथयामि ते। ह्रीं ॐ जय जय श्री मार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये श्री जगदम्बार्पणमस्तु इति चतुर्थोऽध्यायः। अथ पंचमोऽध्यायः। ओम अस्य श्री उत्तरचरित्रस्य रुद्र ऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमा शक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदः स्वरूपं श्री महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः। ध्यानम्। ओम घण्टाशूलहलानि शङ्खमुसले चक्रं धनुषायकम् हस्ताब्जय ददतीं घनान्तविलस छीदांशुतुल्यप्रभां गौरी देहसमुद्भवां त्रिजगता माधारभूतां महा पूर्वा मत्र सरस्वते मनुभजे शुम्भादिदैत्यादिनीम्। ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्यामसुराभ्यां शचीपतेः त्रैलोक्यं यज्ञभागाश्च कृता मदबलाश्रयात् तावेव सूर्यतां तद्वदधिकारां तथैन्दवं कौबेरमदयाम्यं च चक्राते वरुणस्य च तावेव पवनर्धी च चक्रतुर्वह्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः कृताधिकारास्तिदशा स्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं स्मरन्त्यपराजितां तयास्माकं वरो दत्तो यथा पत्सु स्मृताखिलाः भवतां नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं जगमुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुवुः। देवाऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मतां रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः। ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः। कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कूर्मो नमो नमः। निरुत्यै बुभृतां लक्ष्मै सर्वाण्यै ते नमो नमः। दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यातै तथैव कृष्णायै धूम्रायै सततं नमः। अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः। नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै नमस्तस्यै
नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः। चितिरूपेण या कृष्णमेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः। सुतासुरै पूर्वमदिष्टसंश्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः। या साम्प्रतं चोद्धतदैत्यतापितैः रश्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः। ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययोतो ये जाह्नव्या नृपनन्दन। सा ब्रवीत्तान् सुरान् सुरभूर्भवद्भिः स्तूयतेऽत्र का शरीरकोशतश्चास्याः समुद्भूता ब्रवीच्छिवा स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समैतैः समरे निशुम्भेन पराजितैः शरीरकोशाद्यत्यस्याः पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते। तस्यां विनिर्गतायां तु कृष्णाभूत् सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च भृत्यौ शुम्भनिशुम्भयोः ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काप्यास्ते स्त्री महाराज भासयन्ती हिमाचलं नैव तादृक् क्वचिद्रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काप्यसौ देवी गृह्यातां चासुरेश्वर स्त्रीरत्नमतिचारभङ्गी द्योतयन्ती दिशस्ति सा तु तिष्ठति दैत्येन्द्र तां भवान् दृष्टुमर्हति। यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे। ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजाततरुश्चायं तथैवोच्चैः श्रवाहयः विवानं हंससंयुक्त मे ततिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीद्वेधसोद्भुतं निधिरेश महापद्मः समानीतो धनेश्वरात् किञ्जल्कीलीं ददौ चाब्धिर्मालामम्लानपङ्कजां क्षत्रं देवारुणं गेहे काञ्चनस्रावि तिष्ठति तथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तिदा नाम शक्तिरीशत्वया हृता पाशासलिलराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्याब्धिजाताश्च समस्ता रत्नजायतः वह्निरपि ददौ तुभ्यमग्निशोचे स वाससि एवं दैत्येन्द्र रत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते। ऋषिरुवाच निशम्येति वचः शुम्भ स तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महासुरम् इति चेतित वक्तव्या सा गत्वा वचनान्मम
तथा चाभेति सम्प्रीत्या तथा कार्यं त्वया लघु स तत्र गत्वा तत्रास्ते शैलोद्देशे दिशोभने सा देवी तां ततः प्राह सलक्षणं मधुरया गिरा दूत उवाच देवी दैत्येश्वरः शुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः अव्याहताज्ञः सर्वासु यः सदा देवयोनिषु निर्जिताखिलदैत्यारिः स यदाह शृणुष्व तत् मम त्रैलोक्यमखिलं मम देवा वशानुगाः यज्ञभागानहं सर्वा नुपश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः तथैव गजरत्रं च हत्वा देवेन्द्रवाहनं क्षीरोदमथनोद्भूत मस्वरत्नं ममामरैः उच्चैः श्रवससंज्ञं तत्प्रणिपत्यं समर्पितम् यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतां तां त्वां देवी लोके मन्यामहे वयं सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयं मां वा मानुजं वापि निशुम्भमुरुविक्रमं भजत्वं चञ्चलापाङ्गी रत्नभूतासि वै यतः परमैश्वर्यमतुलं प्राप्स्यसे मत्परिगृहात् एतद्बुद्ध्या समालोच्य मत्परिगृहतां व्रज ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तः स्मिता जगौ दुर्गा भगवती भद्रा येदं धार्यते जगत् देव्योवाच सत्यमुक्तं त्वया नात्र मिथ्या कञ्चित् त्वयोदितं त्रिलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः किं त्वत्र यत्प्रतिज्ञातं मिथ्या तत्क्रियते कथं श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो मां जयति संग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके समे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महासुरः मां जित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघु दूत उवाच अवलिप्तासि मयि त्वं देवि ब्रूहि ममाग्रतः त्रैलोक्ये कः पुमांस्तिष्ठे दग्रे शुम्भ निशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवा न वै युधि तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्रीत्वमेकिका इन्द्राद्याः सकला देवास्तथुर्येषां न संयुगे शुम्भादीनां कथं तेषां स्त्री प्रस्यासि सम्मुखं सा त्वं गच्छ मयैवोक्ता पार्श्वं शुम्भ निशुम्भयोः केशाकर्षणनिर्धूत गौरवामागमिष्यसि देव्यौवाच एवमेतद्बले शुम्भो निशुम्भश्चातिवीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा सत्वं गच्छ मयोक्तं तदेतत्सर्वमादृतः तदा चक्ष्वासुरेन्द्राय सदयुक्तं करोतु तत् ॐ जय जय श्रीमार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये श्रीजगदम्बार्पणमस्तु। अथ षष्ठोऽध्यायः ध्यानम्। ॐ नागाधीश्वरविष्टरां फणिफणोत्तंसोरुरत्नावली भास्वद्देहलतां दिवाकरनिभां नेत्रत्रयोद्भासितां मालाकुम्भकपालनीरजकरां चन्द्रार्धचूडां परां सर्वज्ञेश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये। ॐ ऋषिरुवाच इत्याकर्णवचो देव्या सदूतो मर्षपूरितः समाचष्ट समागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्य मा कर्ण्यासुरराट् ततः सक्रोधः प्राह दैत्यानामधिपं धूम्रलोचनम् हे धूम्रलोचनाशुस्त्वं स्वसैन्यपरिवारितः तमाने बलाद्दुष्टां केशाकर्षणविह्वलाम् तत्परित्राणदः कश्चित् तदिवोत्तिष्ठते परः सहन्तव्यो मरो वापि यक्षो गन्धर्व एव वा। ऋषिरुवाच तेनाज्ञप्तस्तदा शीघ्रं स दैत्यो धूम्रलोचनः वृतः षष्ट्या सहस्राणामसुराणां द्रुतं ययो स दृष्ट्वा तां ततो देवीं तुहिनाचलसंस्थितां जगादोच्चै प्रजाहीति मूलं शुम्भनिशुम्भयोः न चेत्प्रीत्याद्य भवति मद्भर्तारमुपैष्यति ततो बलान्नयाम्येष
केशाकर्षणविह्वलां देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेवं तथा किं ते करोम्यहम् ऋषिरुवाच इत्युक्तः सोऽभ्यधावत्ता मसुरो धूम्रलोचनः हुङ्कारेणैव तं भस्म सा चकाराम्बिका ततः अतः क्रुद्धं महासैन्य मसुराणां तथाम्बिका ओवर्षशायकैस्तीक्ष्णैस्तथा शक्तिपरस्वथैः ततोधुतशटः कोपात् कृत्वा नादं सुभैरवं पपातासुरसेनायां सिंहो देव्या स्ववाहनः कांश्चित्करप्रहारेण दैत्यानास्येन चापरान् आक्रम्य चादरेणान्यान् स जगान महासुरान् येषांश्चित् पाटयामास नखैकोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्नबाहुशिरसः कृतास्तेन तथा परे पपौ च रुधिरं कोष्ठा धन्येषां धृतकेसरः क्षणेन तद्बलं सर्वं क्षयं नीतं महात्मना तेन केसरिणा देव्या वाहनेनातिकोपिना श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलं च क्षयितं कृष्णं देवी केसरिणा ततः चुकोपदैत्याधिपतिः शुम्भः प्रस्फुरिताधरः आज्ञापयामास ततो चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्डबलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु केशे स्वाकृष्यमद्भावा यदि वः संशयो युधि तदा शैषायुधैः सर्वैः रसुरैर्विनिहन्यतां तस्यां मतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम्। ओम जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये श्री दुर्गार्पणमस्तु। अथ सप्तमोऽध्यायः ध्यानं ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिशकलधरां वल्लकीं वादयन्तीं कल्लाराबद्धमालां नियमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासि भालाम्। ओम ऋषिरुवाच आज्ञिप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेता यूरभ्युद्यतायुधाः ददृशुस्ते ततो देवी मीसद्धाशां व्यवस्थितां सिंहस्योपरि शैलेन्द्र शृङ्गे महति काञ्चने ते दृष्ट्वा तां समादातु मुद्यमं चक्रुरुद्यताः आकृष्टचापास्यधरास्तथान्ये तत्समीपगाः तथा कोपं चकारोच्चैरम्बिका तानरीन् प्रति कोपेन चास्या वदनं मसीवर्णमभूत्तदा भ्रकुटीकुटिलात्तस्या लाटफलकाद्रुतं कालीकरालवदना निष्क्रान्ता शिपाशिनी विचित्रखड्वाङ्गधरा नरमाला विभूषणा द्वीपिचर्मपरिधाना शुष्कमांसादिभैरवा अतिविस्तारवदना जिह्वाललनभीषणा निमग्ना रक्तनयना नादापूरितदिङ्मुखा सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणामभयक्षत तद्बलम् पार्ष्णिग्राहाङ्कुशग्राह्योदघण्टा समन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योधं तुरगै रथं सारथिना सह निक्षिप्य वक्त्रे दशनैर्चरवयन्त्यति भैरवम् एवम् एकं जग्राह केशेषु ग्रीवायामपमथ चापरं पादेनाक्रम्य चैवान्यमुरसान्यमपोथयत् तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथा सुरैः मुखेन जग्राहरुषा दशनैर्मथितान्यपि बलिनां तद्बलं सर्वमसुराणां दुरात्मनां ममर्दा भक्षयच्चान्या नन्याश्चाताडयत्तथा असिना निहता केचित् खड्वाङ्गताडिताः जगमृविनाशमसुरा दन्ताग्राहविहतवितास्तथा क्षणेन तद्बलं सर्वमसुराणां निपातितं
दृष्ट्वा चण्डो बिम्भिदुद्राव तां कालीमतिभीषणां सरवर्षैर्महाभीमैर्भीमाक्षी तां महासुरः क्षादयामास चक्रैश्च मुण्डक्षिप्तैः सहस्रशः तानि चक्राण्यनेकानि विशमानानि तन्मुखं बभूर्यथा कबिम्बानि सुबहूनि घनोदरं ततो जहाशातिरुषा भीरं भैरवनादिनी काली करालवक्त्रान्तर्दुर्दर्शदशनोज्ज्वला उत्थाय च महासिंहं देवी चण्डमधावत गृहीत्वा चास्य केशेषु शिरस्ते नासिनाञ्छिनत् अथ मुण्डोऽभ्यधावत्तां दृष्ट्वा चण्डं निपातितं तमप्यपातयद्भूमौ सा खड्गां विहतारुषा अथ शेषं ततः सैन्यं दृष्ट्वा चण्डं निपातितं कुण्डं च सुमहावीर्यं दिशो भेजे भयातुरं शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टः शमिश्रमभ्येत्य चण्डिकां मया तवात्रो बृहतो चण्डमुण्डौ महापशु युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि ऋषिर उवाच तावानीतौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीं कल्याणी ललितं चण्डिकां वचः यस्माच्चण्डं च मुण्डं च गृहीत्वा तमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यसि। ओम जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये श्री जगदम्बार्पणमस्तु। इति सप्तमोऽध्यायः। अथ अष्टमोऽध्यायः। ध्यानम्। ओम अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमाधिविरावृतां मयूखैरहमित्येव विभावये भवानीम्। ओम ऋषिरुवाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु सैन्येषु क्षयिते स्वसुरेश्वरः तथा कोपपराधीन चेता शुम्भप्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः। अद्य सर्वबलैर्दैत्या षडशीतिरुदायुधाः कम्बूनां चतुरशीतिर्निर्यां दूषबलैर्वृताः कोटिवीर्याणि पञ्चाशदशुराणां कुलानि वै शतं कुलानि धौम्राणां निर्गच्छन्तु ममाज्ञया कालकादो हृदा मौर्याः कालकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगां महासैन्य सहस्रैर्बहुभिव्रतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं द्यास्वनैः पूरयामास धरणी गगनान्तरं ततः सिंहो महानाद मतीव कृतवान् नृप घण्टास्वनेन तन्नाद मम्बिका चोपबृंहयत् धनुर्या सिंहघण्टानां नादापूरितदिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितानना तं निनादमुपश्रित्य दैत्यसैन्यैश्चतुर्दिशं देवी सिंहस्तथा काली सरोषैः परिवारिताः एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषां भवायामरसिंहानां मतिवीर्यबलान्विताः ब्रह्मेशगुः विष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो निष्क्रम्य तद्रूपैश्चण्डिकां ययुः यस्य देवस्य तद्यद्रूपं यथा भूषणवाहनं तद्वदेव हि तत्शक्ति रसुरान् योद्धुमाययौ हंसयुक्तविमानाग्रे साक्षशूद्रकमण्डलुः आयाता ब्रह्मणः शक्तिर्ब्रह्माणी साभिधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमव्याययो दैत्या नम्बिका गुरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदाशारङ्ग खड्गहस्ताभ्युपाययौ यज्ञवाराहमतुलं रूपं व्याभ्रतो हरे शक्ति साप्याययौ तत्र वाराहीं बिभ्रति तनुं नारसिंहेन सिंहस्य बिभ्रति सदृशं वपुः
प्राप्ता तत्र सटाक्षेपक्षिप्तनक्षत्रसंहतिः वज्रहस्ता तथैवेन्द्री गजराजुपरिस्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा ततः परिवृतस्ता भीरीशानो देवशक्तिभिः हन्यन्तामसुराः शीघ्रं मम प्रीत्याह चण्डिकां ततो देवी शरीरास्तु निष्क्रान्तादिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी सा चा धूम्रजटिलमीशानमपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवा विधिगर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छत बलावले पादत चेद्भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तो मच्छिवा पिशितेन वः यतो नियुक्तो दौत्येन तया देव्या स्वयं शिवदूतीति लोकेऽस्मिंस्ततः साख्यातिमागता ते विश्रुत्वा वचो देव्या सर्वाख्यातं महासुराः अमर्षा पूरिता जगमुर्यत्र कात्यायनि स्थिता ततः प्रथममेवाग्रे सरसकृष्टिवृष्टिभिः वर्षोरुध्यता अमर्षास्तां देवीमरारयः साजतान् प्रहितान् बाणान् शूलशक्तिपरस्वधान् चिच्छेदलीलयाद्माता धरुन्मुक्तैर्महेर्षुभिः तस्याकृतस्तथा काली शूलपातविदारितान् खडवाङ्गपोथितांश्चारीन् कुर्वती व्यचरत्तदा कमण्डलुजलाक्षेप हतवीर्यान् हतौजसः ब्रह्माणि चाकरोञ्छत्रून् येन येन स्मधावती माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान् जघान कौमारी तथा शक्त्याधिकोपना ऐन्द्रीकुलिशपातेन शतसो दैत्यदानवाः पेतुर्विदारिता पृथिव्यां रुधिरौघप्रवर्षिणः तुण्डप्रहारविध्वस्ता दृष्टाङ्ग्रक्षतवक्षसः वाराहमूर्त्यान्यपतंश्चक्रेण च विदारिताः नखैर्विदारिताश्चान्यान् भक्षयन्ति महासुरान् नारसिंही च चाराजौ नादापूर्णदिगम्बरा चण्डाट्टहासैरसुराः शिवदूत्यविदूषिताः पेतुपृथिव्यां पतितांस्तांश्च खादाधसा तदा इति मात्रगणं क्रुद्धं मर्दयन्तं महासुरं दृष्ट्वाभ्युपायैर्विविधैर्नेषुरुदेवारिसैनिकाः पलायन् परां दृष्ट्वा दैत्यान् मात्रगणार्दितान् योद्धुमभ्याययो क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः युधे स गदापाणि इन्द्रशक्त्या महासुरः तश्चैन्द्री स्ववज्रेण रक्तबीजमताडयत् कुलिशेनाहतस्य बहुशुस्रावशोणितं समुत्तस्तुस्ततो दे योधा सद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीराद्रिक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीरबलविक्रमाः ते चापि युधस्तुत्र पुरुषा रक्तसम्भवाः समं मात्रविरुस्त्युग्र शस्त्रपातादिभीषणं पुनश्च वज्रपातेन शतमस्य शिरो यदा ववाहरक्तं पुरुषास्ततो जाता सहस्रशः वैष्णवी समरे चैनं चक्रेणा विजगानः गदया ताडयामास ऐन्द्रीतमसुरेश्वरं वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जघान कौमारी वाराही तददासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं सजापि गदया दैत्यः सर्वा एवाहनत्पृथक् मात्रः कोपसमाविष्टो रक्तबीजो महासुरः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तो हस्तेन संशतशोऽसुराः तैश्चासुरासृक्सम्भूतैरसरसुरैः सकलं जगत् व्याप्तमासीत् ततो देवा भयमाजगमुरुत्तमं तान् विष्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मत्स्यस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान्
रक्तबिन्दो प्रतीच्छत्वं वक्त्रेणानेन वेगिना भक्षयन्ति चररणे तदुत्पन्नान् महासुरान् एमे सक्षयं दैत्यः क्षीणरक्तो गमिष्यति भक्षमाणास्त्वया चोग्रा न चोत्पद्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजगानतम् मुखेन काली जग्रेः रक्तबीजस्य शोणितं ततो सा वा जघानाथ गदया तत्र चण्डिकां चास्या वेदनां चक्रे गदापातोऽल्पिकामपि तस्याः तस्य देहात्तु बहुशुश्रावशोणितम् इतस्ततत्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गता येस्या रक्तपातान् महासुराः तांश्च खादाथ चामुण्डा पपौ तस्य च शोणितं देवे शूलेन वज्रेण बाणैरसिभिरिष्टिभिः जघान रक्तबीजं तं चामुण्डापीतशोणितं सपपातमही पृष्ठे शस्त्रसङ्घसमाहतः नीरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षमतुला मुवापुस्त्रीदशा नृप तेषां मातृगणो जाता नरदासंमदोद्धतः। ओं जय जय श्री मार्कण्डे पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये श्रीजगदम्बार्पणमस्तु इति अष्टमोऽध्यायः। अथ नवमोऽध्यायः। ध्यानम्। ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः बिभ्राणबिन्दुशकला भरणं त्रिनेत्रा मर्धां विकेशमनिशं वपुराश्रयामि। राज उवाच विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्रितमाहात्म्यं रक्तबीजवधाश्रितं भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः। ऋषिरुवाच चकारकोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च अते स्वन्येषु चाहवे अन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन् निशुम्भोऽथ मुख्यया सुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्ठपुटा क्रुद्धा हन्तुं देवीमुपाययुः। आजगामि महावीर्यः शुम्भोऽपि स्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः। ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोग्रं मेघयोरिव वर्षतौ चिच्छेदास्तांश्चरांस्ताभ्यां चण्डिका स्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् अताडयन्मूर्ध्नि सिंहं देव्या वाहनमुत्तमं ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमं निशुम्भस्याशु चिच्छेद चर्मचाप्याष्टचन्द्रकं छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः तामप्यस्तुजिधा चक्रे चक्रेणाभिमुखागताम् कोपाद्मातो निशुम्भोऽथ शूलं जग्राह दानवा आयातं मुष्टिपातेन देवी चच्चाप्यचूर्णयत् आविध्यादगदां सोऽपि चिक्षेप चण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्वत्मागता तथा परशुहस्तं तमायान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघैर्पातयद्भूतले तस्मिन् निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्धः प्रययो हन्तुरम्बिकां सरतस्तस्तदात्युच्चैर्गृहीतपरमायुधैः भुजैरष्टाभिरतुलैर्व्याप्याशेषं बभौ नभः तमायान्तं समालोक्य देवी शङ्खममादयत् या शब्दं चापि धनुश्चकारातीव दुस्सहं पूरयामास ककुभो निजघण्टास्तनेन च समस्तदैत्यसैन्यानां तेजोवद्विधायिना तस्सिंहो महानादैस्त्याजिते भमहामदैः पूरयामास गगनं गां तथैव दिशो दश ततः काली समुत्पत्य गगनं क्ष्मामताडयत् कराभ्यां तन्निनादेन
प्राक्स्वनास्ते तिरोहिताः अट्टाट्टहासमशिवं शिवदूती चकारः तैः शब्दैरसुरास्त्रेषु शुम्भाकोपं परं ययो दुरात्मस्तिष्ठतिष्ठेति व्याजहाराम्बिका तद्यदा तदा जयेत्यभिहितं देवैराकाशसंस्थितैः शुम्भेनागत्यया शक्तिर्मुक्ता ज्वालादिभीषणम् आयान्ति वह्निकूटाभा सा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरं निर्घातनिस्तुनो घोरो जितवानमनीपते शुम्भमुक्ताञ्चरान् देवी शुम्भस्तत्प्रहिताञ्चरान् चिच्छेद स्वसुरैरग्रुग्रै शतशोऽथसहस्रशः ततः सा चण्डिका क्रुद्ध्वा शूलेनाभिजगानतम् सदा विहतो भूमौ मूर्छितो निपपातः यतोऽनुशुम्भः सम्प्राप्य चेतनामात्तकार्मुकः आजघान शरीरदेवीं कालीं केशरिणं तथा पुनश्च कृत्वा बाहुना मयुतं धनुजेश्वरः चक्रायुधेन दितिजश्छादयामास चण्डिकां ततो भगवती क्रुद्धा दुर्गार्तिनाशिनी जिच्छेदतानि चक्राणि स्वसरैः सायकांसतान् ततो निशुम्भो वेगेन कदा मादाय चण्डिकाम् अभ्यधावत् वै हन्तुं दैत्यसेना समावृतः तस्यापतते वासु गदां किक्षेद चण्डिका खड्गेन शितधारेण शितशूलं समाददे शूलहस्तं समायान्तं निशुम्भमरार्दनं प्रतिविव्याधशूलेन वेगाविद्धेन चण्डिका भिन्नस्य तस्य शूलेन दयान्निसृतोपरः महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन् दस्य निष्क्रामतो देवी रहस्य सनवत्ततः शिरश्चिच्छेद खड्गेन ततो सा उपतद्भुवि तथा सिंहश्चखादोग्रं दृष्ट्वा क्षुण्णशिरोधरान् असुरांस्तां तथा काली शिवदूती तथा परान् कौमारी शक्तिर्भिन्ना केचिन्नेषुरमहासुराः ब्रह्माणि मन्त्रपूतेन तोयेनान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्नापेतुस्तथा परे वाराही तुण्डघातेन गेचिच्चूर्णीकृता भुवि खण्डं खण्डं च चक्रेण वैष्णव्यादानवाः कृताः वज्रेण च इन्द्रे हस्ता क्रविमुक्तेन तथा परे केचिद्विने सुरसुराः केचिन्नष्टा महाहवात् भक्षिताश्च परे काली शिवदूती मृगाधिपैः। ओम जय जय श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये श्रीजगदम्बार्पणमस्तु। नवमोऽध्यायः। दशमोऽध्यायः। ध्यानम्। ओम उत्तप्त हेमरुचिरां रविचन्द्रवह्नि नेत्रां धनुश्शरयुताङ्कुशपाशशूलं रम्यैर्भुजैश्च ददतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृतेन्दुलेखाम्। ॐ ऋषरुवाच निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसंवितम् हन्यमानं बलं चैव शुम्भक्रुद्धो ब्रवीद्वचः बलावलेपाद्दुष्टे त्वं मां दुर्गे गर्भमावह अन्यासां बलमाश्रित्य युध्यसे यातिमानिनी। देव्योवाच एकैवाहं जगत्यत्र द्वितीया कामा परा पश्यैता दुष्टमस्मय्येव विश्वन्तो मद्विभूतयः। ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयं तस्या देव्यास्तनो जग्मु एकैवासीत् तदाम्बिका। देव्योवाच अहं विभूत्या बहुभिः गृहरूपैः यथा स्थिता तत्संहृतं मयैकैव तिष्ठाम्याजौ स्थिरो भव। ऋषरोवाच ततः प्रवृत्ते युद्धं देव्या शुम्भस्य चोभयोः पश्येतां सर्वदेवानामसुराणां च दारुणं शरवर्षैः शितैः शस्त्रैस्तथास्त्रैश्चैव दारुणैः। तयो युद्धमभूद्भूयः सर्वलोकभयङ्करं दिव्यान्यस्त्राणि शतशो मुमुचे यान्यथाम्बिका प्रभञ्जतानि दैत्येन्द्रस्तत्प्रतिघातकर्तृभिः मुक्तानि तेन शास्त्राणि दिव्यानि परमेश्वरी प्रभञ्जलीलयैवोग्रा ओङ्कारोच्चारणादिभिः
ततः शरशतैर्देवी माच्छादेदसोऽसुरः सा विदत्कुपिता देवी धनुश्चिच्छेदशेषुभिः छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथा ददे चिच्छेदद्देवि चक्रेण तामुप्यस्य करे स्थितां ततः खड्गमुपादाय शतचन्द्रं च भानुमत् अभ्यधावत्तदा देवीं दैत्यानामधिपेश्वरः तस्यापतते वासो खड्गं चिक्षेद चण्डिका धनुर्मुक्तैर्शितैर्बाणैः चर्मकाचार्ककरालयम् हता स्वः स तदा दैत्यश्चिन्नधन्वा विशारदिः जग्राहामुद्गरं घोरा मुम्बिकानि धनोद्यतः इच्छेदापतस्य मुद्गरं निशितैः सरैः तथापि सोऽभ्यधावत्तां मुष्टिमुद्यम्य वेगवान् समुष्टिं पातयामास हृदये दैत्यपुङ्गवः देव्यास्तं चापि सा देवी तलेनोरस्य ताडयत् तलप्रहाराभियतो निपपात महीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्य च प्रगृह्योच्चैर्देवीं गगनमास्थितः तत्रापि सा निराधारा युधे तेन चण्डिका नियुद्धं खे गदा तदा दैत्य चण्डिका च परस्परं चक्रतो प्रथमं सिद्ध मुनिविस्मयकारकम् ततो नियुद्धं सुचिरं कृत्वा तेनां विकासः उत्पात्य भ्रामयामास क्षेपधरणीतले स क्षिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगितः अभ्यधावत् दुष्टात्मा चण्डिकानिधनेच्छया रमायान्तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यां पातयामास युक्त्वा शूलेन वक्षसि सगतासु पातोर्व्या देवी शूलाग्रवीक्षतः चालयन् सकलां पृथिवीं साब्दिद्वीपां सपर्वतां तत्प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत्स्वास्थ्यमतीवाप नर्मलं चाभुवन्नपः उत्पातमेघासोल्काये प्रागासंस्ते संययुः सरितो मार्गवाहिन्यस्तथा संसत्रपादिते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवुर्निहते तस्मिन् गन्धर्वाः सलिलं जगो अवादयंस्तथैवान्ये निनतुप्साप्सरोगणाः ओ पुण्यास्तथा वाता सुप्रभो भूद्दिवाकरः जज्जलुश्चाग्नयः शान्ता शान्तादिग्जनितस्वनाः ओं जय जय श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्मये श्रीजगदम्बार्पणमस्तु इति 10मोऽध्यायः। अथ 11 ध्यानम् ॐ बाररविद्युतिमिन्दुकिरीटां तुङ्गकुचां नयनत्रययुक्तां स्मेरमुखीं वरदाङ्कुशपाशा भीतिकरां प्रभजे भुवनेशीम् ॐ ऋषिरुवाच देव्या हते तत्र महासुरेन्द्रे सेन्द्राः सुरावह्निपुरोगमास्तां कात्यायनीं तुष्टुवुरिष्टलाभाद् विकाशिवक्त्राब्जविकाशिताशाः देवि प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवि चराचरस्य आधारभूता जगतस्त्वमेका महीस्वरूपेण यतः स्थितासि अपां स्वरूपस्थितया त्वयैत दाप्यायते कृष्णमलङ्घ्य वीर्ये त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतुः विद्याः समस्तास्तव देवि भेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत् का ते स्तुतिस्तव्यपरापरोक्तिः सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनी स्त्वं स्तुतास्तुतये का वा भवन्तु परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणि नमोऽस्तु ते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरतौ शक्ते नारायणि नमोऽस्तु ते सर्वमङ्गलमाङ्गल्ये
शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणि नमोऽस्तुते। शरणागतदीनार्त परित्राणपरायणे सर्वस्यार्ति हरे देवी नारायणि नमोऽस्तुते। हंसयुक्तविमानस्थे ब्रह्माणि रूपधारिणि कौशाम्भक्षरिके देवी नारायणि नमोऽस्तुते। त्रिशूलचन्द्राहिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणि नमोऽस्तुते। मयूरकुक्कुटवृते महाशक्तिधरे नघे कौमारी रूपसंस्थाने नारायणि नमोऽस्तुते। शङ्खचक्रगदाशार्ङ्ग गृहीत परमायुधे प्रसीद वैष्णवे रूपे नारायणि नमोऽस्तुते। गृहीतो ग्रहमाचक्रे दृष्टो धृतवसुन्धरे वराहरूपिणि शिवे नारायणि नमोऽस्तुते। नृसिंहरूपेणोग्रेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणि नमोऽस्तुते। किरीटिनी महावज्रे सहस्रनयनोज्ज्वले वृतप्राणहरे चैन्द्रे नारायणि नमोऽस्तुते। शिवदूती स्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणि नमोऽस्तुते। दंष्ट्राकरालवदने शिरोमाला विभूषणे चामुण्डे मुण्डमथने नारायणि नमोऽस्तुते। लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टिस्वधे ध्रुवे महारात्रे महाविद्ये नारायणि नमोऽस्तुते। मेधे सरस्वतिवरे भूते बाभ्रवितामसि नियते त्वं प्रसीदेशे नारायणि नमोऽस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोऽस्तुते। एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभीतिभ्यः कात्यायनि नमोऽस्तुते। ज्वालाकरालमत्युग्र मशेषासुरसूदनं त्रिशूलं पातु नो भीतेर्भद्रकाली नमोऽस्तुते। हिनस्ते दैत्यतेजांसि स्वनेना पूरया जगत् सा घण्टा पातु नो देवी पापेभ्यो नः सुतानि वा। असुरासृक्स्वसा पङ्कचर्चितस्ते करोज्ज्वलः शुभाय खड्गो भवतु चण्डिके त्वां नता वयं। रोगान् शेषानपहंसि तुष्टा हृष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता याश्रयतां प्रयान्ति। एतत्कृतं यत्कथनं त्वयाद्य धर्मद्विषां देवि महाशुराणां रूपैरनैकैर्बहुधा त्वमूर्तिं कृत्वाम्बिके तत्प्रकरोति कान्या। विद्यासु शास्त्रेषु विवेकदीपे स्वाध्येषु वाक्येषु च का त्वदन्या। मम त्वगर्तेति महान्धकारे विभ्रामयत्येतदतीव विश्वम्। रक्षांसि यत्रोर्ग्रविशश्च नागा यत्रारयो दस्युबलानि यत्र दावानलो यत्र तथाब्धिमध्ये तत्र स्थिता त्वं परिपासि विश्वम्। विश्वेश्वरी त्वं परिपासि विश्वम् विश्वात्मिका धारयसीति विश्वम्। विश्वेशवन्द्या भवति भवन्ति विश्वाश्रया ते त्वयि भक्तिनम्राः। देवि प्रसीद परिपालय नो ऋभीते नित्यं यथासुरवधा ददुनैव सद्यः। पापानि सर्वजगतां प्रशमं नयाशु उत्पातपाकजनितांश्च महोपसर्गान्। प्रणतानां प्रसीद त्वं देवि विश्वार्तिहारिणि त्रैलोक्यवासिनामीड्ये लोकानां वरदा भव। देव्युवाच वरदाहं सुरगणा वरं यन्मनसेच्छथ तं वृणुध्वं प्रयच्छामि जगतामुपकारकं। देवाऊचुः सर्वा बाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरिविनाशनम्। देव्युवाच वैवस्वतेऽन्तरे प्राप्ते अष्टाविंशतिमे युगे शुम्भो निशुम्भश्चैवान्या
उत्पत्स्येते महासुरौ नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनी पुनरप्यतिरौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वै प्रचित्तांस्तु दानवान् भक्षयन्त्यांश्चान्तानुग्रान् वै प्रचित्तान् महासुरान् रक्तादन्ता भविष्यन्ते दाडिमी कुसुमोपमाः ततो मां देवताः स्वर्गे मर्त्यलोके च मानवाः स्तुवन्तो व्याहरिष्यन्ते सततं रक्तदन्तिकाम् भूयश्च शतवार्षिक्या मनावृष्ट्या मनम्भसि मुनिभिः संस्तुता भूमौ सम्भविष्याम्ययो निजा ततः शतेन निरेक्त्राणां निरीक्षिष्यामि यन्मुनीन् कीर्तयिष्यन्ति मनुजाः शताक्षेमिति मां ततः ततोऽहमखिलं लोकमात्मदेहसमुद्भवैः भरिष्यामि शुराशाकैः प्रावृष्टैः प्राणधारकैः शाकम्भरीति विख्यातिं तदा याम्यामहं भुवि तत्रैव च वदिष्यामि दुर्गमाख्यं महासुरं दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनीनां त्राणकारणात् तदा मां मुनयः सर्वे स्तोष्यन्त्यानम्रमूर्तयः भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदारुणाख्यस्त्रैलोक्ये महाबाधां करिष्यति तदाहं भ्रामरं रूपं कृत्वा संख्येय षट्पदं त्रैलोक्यस्य हितार्थाय वधिष्यामि महासुरं भ्रामरीति च मां लोकास्तदा स्तोष्यन्ति सर्वतः इत्थं यदा यदा बाधा दानवोत्था भविष्यति तदा तथावतीर्याहं करिष्याम्यरिसंक्षयम् ओम जय जय श्री मार्कंडे पुराणे सावर्णिके मन्वन्तरे देवी महात्मये श्री जगदम्बार्पणमस्तु। अथ द्वादशोऽध्यायः ध्यानम्। ॐ विद्युद्दामसमुप्रभां मृगपतिस्कन्धस्थितां भीषणां कन्याभिः करवालकेटविलसद्वस्दाभिरासेविताम् हस्तैश्चक्रगदाशिकेटविशिखां शापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। ॐ देव्यो उवाच एभिस्तवैष्यमान् नित्यं तोष्यते यः समाहितः तस्याहं सकलां बाधां नाशयिष्यामि संशयम्। मधुकैटभनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ते तद्वत् पदं शुम्भनुशुम्भयोः अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम महात्म्यमुत्तमम् अतेषां दुष्कृतं किञ्चित् दुष्कृतोत्थानचापदः भविष्यति न दारिद्र्यं न चैवेष्टवियोजनं शत्रुतो न भयं तस्य दुःस्थितो वानराजतः सहस्रान्लयतो योगात् कदाचित् सम्भविष्यति तस्मान्मयि तन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्यैनं हि तत्। उपसर्गानशेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातं माहात्म्यं शमयेन्मम तत्रैतत्पठ्यते सम्यक् नित्यमायतने मम सदा न तद्विमोक्षामि सान्निध्यं तत्र मे स्थितं। परिप्रदाने पूजाय भग्निकार्ये महोत्सवे सर्वं ममैतच्चरित उच्चार्यं श्राव्यमेव च जानता जानता वापि बलिपूजां तथा कृतं प्रतिचिष्याम्यहं प्रीत्या मन्निहोमं तथा कृतं। शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां ममैतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वाबाधाविनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। श्रुत्वा ममैतन्माहात्म्यं तथा चोत्पत्तयः शुभाः पराक्रमं च युद्धेषु जायते निर्भयः पुमान्।
रिभवः संशयं यान्ति कल्याणं चोपपद्यते नन्दते च कुलं पुंसा माहात्म्यं मम शृण्वतां शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडास्तु चोग्रासु माहात्म्यं शृणुयान् मम उपसर्गाः शमं यान्ति ग्रहपीडास्तु दारुणाः दुःस्वप्नं च नभिर्दृष्टिं सुस्वप्नमुपजायते बालग्रहा विभूतानां बालानां शान्तिकारकं सङ्घातभेदे च नृणां मैत्रीकरणमुत्तमं दुर्वृत्तानां शेषाणां बलहानिकरं परं लक्षोभूतपिशाचानां पठनादेवनाशनं सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकं पूर्वपशुपुष्पार्घ्यधूपैश्च गन्धदीपैस्तथोत्तमैः विप्राणां भोजनैर्होमैः भ्रोक्षणीयैरहर्निशम् अन्यैश्चाविदर्भोगैर्प्रदानैर्वत्सरेण या प्रीतिर्मे क्रियते सास्मिन् सकृत्सु चरिते श्रुते श्रुतं हरति पापानि तथारोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो धन्वनां कीर्तनं मम युद्धेषु चरितं यन्मे तुष्टदैत्यनिबर्हणं तस्मिन् श्रुते वैदि कृतम् अयं पुंसा न जायते युष्माभिः स्तुतयो याश्च ब्रह्मर्षिभिः कृताः ब्रह्मणा च कृतास्तास्तु प्रयच्छन्ति शुभां मतिम् अरण्ये प्रान्तरे वापि दावाग्निपरिवारितः दस्युभिर्वावृतः शून्ये गृहीतो वापि शत्रुभिः सङ्घव्याघ्रानुयातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्तो वध्यो बन्धगतोऽपि वा आगूर्णितो वा वातेन स्थापोते महार्णवे पतत्सु चापि शस्त्रेषु सङ्ग्रामे वृषदारुणे सर्वा बाधासु होरासु वेदनाभ्यर्थितोऽपि वा स्मन्ममैतच्चरितं नरो मुच्येत सङ्कटात् मम प्रभावात् सिंहाद्या दस्युवो वैरिणस्तथा दूरादेव पलायन्ते स्मरतश्चरितं मम ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तरधीयत तेऽपि देवा निरातङ्काः स्वाधिकारान् यथा पुरा यज्ञभागभुजः सर्वे चक्रुर्विनिहतारयः दैत्याश्च देव्या निहते शुम्भे देवरिपो युधि जगद्धिंसिने तस्मिन् महोग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषापातालमाययुः एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूयः कुरुते भूप जगतः परिपालनं तैतन्मोह्यते विश्वं सैव विश्वं प्रसूयते सा याचिता च विज्ञानं दृष्ट्वा रिद्धिं प्रयच्छति व्याप्तं तैतत्सकलं ब्रह्माण्डं मनुजेश्वर महाकाल्या महाकाले महामारी स्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यजा स्थितिं करोति भूतानां सैव काले सनातनी बहुकालिनृणां सैव लक्ष्मीर्वृद्धि प्रदा गृहे सैवाभावे तथा लक्ष्मीर्विनाशायोपजायते स्तुता सम्पूजिता पुष्पैर्धूपगन्धादिभिस्तथा ददाति वित्तं पुत्रांश्च मतिं धर्मे गतिं शुभाम्। ओम जय जय श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये श्री जगदम्बार्पणमस्तु इति 12ोऽध्यायः। अथ 13ोऽध्यायः ध्यानम्। ओम बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशवराभीतिर्धारयन्तीं शिवां भजे। ओम ऋषिरुवाच एतत्ते कथितं भूप देवी महात्म्यमुत्तमम् एवं प्रभावा सा देवी एदं धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया तया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तामुपैहि महाराजा शरणं परमेश्वरीम् आराधिता सैव नृणां भोगस्वर्गापवर्गदा। मार्कण्डेय उवाच इति तस्याः वचः श्रुत्वा सुरतः सन्नराधिपः प्रणिपत्य महाभागं तं ऋषिं संसितव्रतं निर्विण्णोति ममत्वेन राज्यापहरणेन च जगाम सन्धिस्तपसे स च वैश्यो महामुने
सन्दर्शनार्थमम्बाया नदीपुलिनसंस्थितः वैश्यस्तपस्तेपे देवी सूक्तं परं जपन् तौ तस्मिन् पुलिने देव्याः कृत्वा मूर्तिं महीमयीम् अहर्णां चक्रतुस्तस्याः पुष्पधूपाग्निदर्पणैः निराहारौ यताहारौ तन्मनस्कौ समाहितौ ददुस्तौ बलिं चैव जगात्रा श्रीगुक्षितम् एवं समाराधयतोस्त्रिवर्षैर्यतात्मनोः परितुष्टा जगद्धात्री प्रत्यक्षं प्राह चण्डिका देव्यौवाच यत्प्रार्थ्यते त्वया भूप त्वया च कुलनन्दना मत्तस्तत्प्राप्यतां सर्वं परितुष्टा ददामि तत् मार्कण्डे उवाच ततो वव्रे नृपो राज्य विभृंसंस जन्मनि अत्रैव निजं राज्यं हतशत्रुबलं बलात् सोऽपि वैश्यस्ततो ज्ञानं वव्रे निर्वण्यमानसः ममेत्यहमति प्राज्ञः सङ्गविच्युतिकारकं देव्य उवाच स्वल्पैरहोभिर्निपृते स्वराज्यं प्राप्स्यते भवान् हत्वा रिपूनस्खलितं तव तत्र भविष्यति मृतस्य भूयः सम्प्राप्य जन्मद्वे वा द्व्यस्वतः शावर्णिको नाम मनुर्भवान् भुवि भविष्यति वैश्यवर्यत्वया यच्च वरोस्मत्तोऽभिवाञ्छितः तं प्रयच्छामि संसिद्धै तव ज्ञानं भविष्यति मार्कण्डे उवाच इति दत्त्वा तयोर्देवी यथाभिलषितं वरं बभूवान्तर्हिता सद्यो भक्त्या ताभ्यां विष्टुता एवं देव्या वरं लब्ध्वा सुरथः क्षत्रियर्षभः सूर्याज्जन्म समासाद्य सावर्णिर्भविता मनुः एवं देव्या वरं लब्ध्वा सुरथः क्षत्रियर्षभः सूर्याज्जन्म समासाद्य सावर्णिर्भविता मनुः क्लीं ओं जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये श्री जगदम्बार्पणमस्तु।